श्रीगुरुभ्यो नमः। श्रीलक्ष्मीवल्लभारम्भां विखनो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। वन्दे श्रीनयनोत्पलस्सहिष्णुं शेषाचलाधीश्वरम् ब्रह्माद्यच्युतपादपद्मयुगलं लोकैकनेत्रोत्सवम् वासिष्ठैः सनकादिभिर्मुनिगणैः संस्तूयमानं सदा भक्तानाम् अखिलार्थदायिनमहं श्रीवेङ्कटेशं गुरुं नमस्सभाय सभापतिभ्यश्च मंचे विराजमानेभ्यः विश्ववैदिक विज्ञान सम्मेलने तृतीय दिवसे तृतीय सत्रस्य अध्यक्षेभ्यः श्रीमद्भ्यः जयराम शर्मा महोदयेभ्यश्च तथैव गोली वेंकट सुब्रह्मण्य शर्मा महाभागेभ्यश्च डीन महोदयेभ्यश्च तथैव सत्रे पत्र समर्पकेभ्यः सर्वेभ्यः श्रोतृभ्यश्च प्रणामांजलिं समर्प्य अस्मिन् दिने वैखानस कल्पसूत्रोक्त मानव विज्ञानम् इति विषयमधिकृत्य यथामति वक्तुमिच्छामि। आधुनिक काले मानव मूल्यानि अत्यंत आवश्यकम् इति मत्वा अहम् एतत् टापिक् स्वीकरोमि। प्रपञ्चे अस्मिन् लभ्यमानेषु नैकविध साहित्येषु वैदिक साहित्यं सर्वोत्तमं सर्वप्रथमं चेति सर्वैः अङ्गीकृत विषयः एव। चत्वारो वेदाः ऋग्यजुस्सामाधर्वणाश्चेति संहिता ब्राह्मणम् आरण्यकम् उपनिषच्चेति प्रतिवेदं चतुर्धा विद्यते। केवल मंत्रभागः संहितेति व्यवह्रियते। तेषां मंत्राणां विविध क्रियाकलापेषु विनियोगो ब्राह्मणेषु दृश्यते। अरण्येषु प्रशान्तचित्तैः वानप्रस्थैः नियमेन पठनीयानां मंत्राणां संकलनं तावदारण्यकम्। संहिता ब्राह्मण आरण्यकानां साररूपो ज्ञानभागः उपनिषन्नाम्ना प्रोच्यते। वेदाध्ययनार्थं वेद तत्व ग्रहणार्थं च शिक्षा व्याकरणं छन्दः कल्पः ज्योतिषं निरुक्तमिति षट् वेदाङ्गानि उपयुज्यन्ते। एतेषां कल्पसूत्राणाम् अध्ययनेन प्राचीन आर्षजीवनं दृष्टिपथमायाति। तेषां जीवने धार्मिक विषयाणां प्राधान्यं मानवीय मूल्यानां पालनं सर्वत्र सन्दृश्यते। कल्पः नाम कल्प्यते सामर्थ्यते वाचिनो व्युत्पन्नो अयं कल्पशब्दः। सामर्थ्यं चेह वेदार्थ ज्ञापकत्वमेव। तादृश सामर्थ्यजनकशास्त्रं सौलभ्यपदच्छन्दोबद्धमेव प्रणीयमानं कल्पसूत्रं भवति। अल्पाक्षरमसन्दिग्धं सारवद्विश्वतोमुखम् हस्तोभमनवद्यं च सूत्रं सूत्रविदो विदुः इति कल्पस्य लक्षणम्। अष्टादश कल्पसूत्रेषु वैखानस कल्पसूत्रं तावत् 32 प्रश्नपरिमितं भवति। प्रश्नभागः पुनः खण्डरूपेण विभक्तः। कल्पसूत्रे अस्मिन् 21तम प्रश्नपर्यन्तं श्रौतसूत्रमिति नाम्ना व्यवह्रियते। तत्र 7 सोमयज्ञानां 7 पाकयज्ञानां विधिविधानं यागकुण्डादीनां निर्माणविधिः यागद्रव्यलक्षणादीनि तैत्तिरीय ब्राह्मणोक्तवत् निरूपितानि। तदनंतर प्रश्न सप्तकं गृह्यसूत्रमिति प्रोच्यते। तत्र निषेकादि शारीरिक संस्काराः 18 पैतृमेधिक विषयाः तत्प्रायश्चित्ताश्च निरूपिताः। प्रश्नत्रये मानवीय मूल्य संबद्धाः धार्मिक जीवन संबद्धाश्च विषयाः प्रोक्ताः। अन्तिमे ऋषिप्रवराः संयुक्ताः। वयं तावत् धर्म संबंधी सूत्र परिशीलनेन तेषां जीवने मानवीय मूल्यानां प्राधान्यं जानीमः। गृह्यसूत्रे अस्मिन् प्रायः 8, 9, 10 प्रश्नेषु मानव धर्म विज्ञान बोधकानि सूत्राणि सन्दृश्यन्ते। प्रकरणे अस्मिन् तानि सूत्राणि त्रिधा विभक्तुं शक्यते। प्रथमं तावत् सामान्य धर्म बोधकानि, द्वितीयं गृहस्थ धर्म संबद्धानि, तृतीयं तु वानप्रस्थ धर्म प्रबोधकानि इति।
प्रथमं सामान्यधर्माः ब्रह्मचारी गृहस्थ वानप्रस्थ सन्यासिनः इति चतुराश्रमभिः अनुचरणीयाः धर्मा एव सामान्यधर्माश्चेति कथ्यन्ते। तत्र प्रथमं माता पिता गुरुर्विद्वांसश्च प्रत्यहम् अभिवादनीयाः। अत्र सूत्रे वैखानस सूत्रे नवम प्रश्ने दशमखण्डे 12 सूत्रः। तद्वत् अन्यत् सूत्राण्यपि एकवारं परिशीलनं चेतु अन्ये बान्धवा विप्रोष्य प्रत्यागत्याभिवन्द्याः इति अन्यत् सूत्रमपि अस्ति। तद्वत् सर्वेषां माता श्रेयसी गुरुः पिता च श्रेयान्। सर्वे स्त्रीणां सर्वेषु स्त्रीणां सर्वासां स्त्रीणां माता श्रेयसी इति। तद्वत् परस्त्रियं युवतीम् अस्पृशन् भूमौ अभिवादयेत्। वन्द्यानां वन्दनात् आयुर्ज्ञानबलारोग्य शुभानि भवन्ति। नित्यं श्रुति स्मृत्युतं कर्म कुर्वन् मनोवाक्काय कर्मभिः शनैः धर्मं समाचरति। ज्येष्ठो भ्राता पितृव्यो मातुलः श्वशुरश्च पितृवत्। पितृश्वसा मातृश्वसा ज्येष्ठभार्या भगिनी ज्येष्ठा च मातृवत् पूजितव्याः इति धर्मसम्बद्ध सूत्राणि अस्ति। एतेषु प्रधानतया मानवसम्बन्धाः परामर्श्यन्ते। प्रायः विना भार्यां सर्वाः स्त्रियः मातृवत् विना पतिं सर्वे पुरुषाः पितृवत् माननीयाः प्रेम्णा आदरणीयाश्चेत् सारो दृश्यते। अल्पपरिवारः आदरणीयः इति निनादः सर्वत्र इदानीं श्रूयते। पूर्वकाले बृहत्परिवारः एकत्र जीवते स्म। बृहत्कुटुम्बेषु जीवनेन मानवीयमूल्यानि सम्यक् ज्ञायन्ते। द्वितीयं गृहस्थधर्माः। गृहस्थजीवने पालनीयाः धर्माः अत्र परामर्श्यन्ते। सायञ्च होमान्ते अतिथीन् अभ्यागतान् प्राशयित्वा मितं प्राश्य पत्न्या शयीता इति दशमप्रश्ने प्रथमखण्डे तृतीयसूत्रः। तद्वत् दशमप्रश्ने अन्यदपि सूत्राणि धर्मोक्तरीत्या लिखितम् अस्ति। परदारान् न संगच्छेत्। यदि परदारान् गच्छेत् चेत् परदारगमनात् आयुः श्रीः ब्रह्मवर्चसं विनश्यति इति सूत्रे अस्ति। असत्यवादां वर्जयति। असत्यात् परं पापं सत्यात् परो धर्मश्च नास्ति। सर्वप्राणिहितः अद्रोहेणैव जीवेत्। स्नातकः राजगुरुश्रेष्ठ रोगी भारभृत् अन्तर्वत्नीनां पन्था देयः। येषां गौरवार्थं पन्था देयः इति। अदत्तेषु उपयुक्तेषु स्वपुण्य चतुर्धांशो जहाति। नग्नां परस्त्रियं विन्मूत्रे च न पश्येत्। देवान् वेदान् राजगुरुमाता पितॄन् विद्वांसं ब्राह्मणान् नावमन्येत। तेषां न निन्देत्। अवमन्ता निन्दकाश्च विनश्यति। सर्वभूतकुत्सां ताडनं च न कुर्वीत। परक्षेत्रे चरन्तीं गां धयन्तं वत्सं च न वारयेत्। अक्षैः क्रीडां प्रेतधूमं बालातपं च वर्जयेत्। स्वपन्तं नावबोधयति इति सूत्राणि बहवः सन्ति। भारतीय गृहस्थजीवनं सर्वप्रपञ्चस्य आदर्शं भवति। वैदेशिकेषु परिवारविषये श्रद्धा न दृश्यते। किञ्च अत्र व्यक्तिगतजीवनमेव प्राधान्यं वहति न तु दाम्पत्यजीवनं। भारतीय आदर्श दाम्पत्यजीवनेन आकृष्टाः वैदेशिकजनाः व्यक्तिजीवने परिवारस्य प्रामुख्यं जानन्ति। तृतीयं वानप्रस्थधर्माः। प्राचीनभारतीयाः प्रपौत्रस्य वा जननानन्तरं कुमारस्य भुजयोः परिवारस्योत्तरदायित्वं निक्षिप्य सपत्नीकः वनानि गत्वा पारमार्थिकजीवनं यापयन्ति स्म। तदेव वानप्रस्थजीवनमिति कथ्यते। वानप्रस्थधर्माः निरूपिताः वैखानसकर्मसूत्रे एवं। धान्यधनसञ्चयं न कुर्वीत। वैश्वदेव होमान्ते अतिथीन् अभ्यागतान् प्राशयित्वा मितं प्राश्नाति।
భూమౌ వీక్ష్య జంతూన్ పరిహరన్ పాదం యసేత్ అధోముఖస్థిష్టన్ భిక్షామాలిప్సేత భిక్షాకాలాదన్యత్ర పరవేష్మన గంతవ్యం వేదాంతేన ధ్యానయోగి తపస్సమాచరతి జలాంజలిం విసృజ్య అభయం సర్వభూతేభ్యో దద్యాత్ ఇది బహవః సూత్రాన్ని సంతి. జీవితస్య అంతిమకాలం తావతు భగవదైకపరత్వం భవేదితి విచింత్య ప్రాచీనాః ఋషయः వానప్రస్థజీవనం ప్రాచీన భారతీయ ఆశ్రమజీవనేషు అన్యతమం కుర్వంతి స్మ. ఆధునికకాలే వనారణ్యాని నామ్యేవ శ్రూయంతే. షష్ఠిపూర్తేరనంతరం జనాః యది యోగ ధ్యానాది మార్గేషు అన్యతమేన ఆశ్రమేషు ప్రశాంతం జీవనం యాపయంతి చేతు బహవః సమస్యాః పరిష్కృతాః భవంతి. తద్వత్ మానవ జన్మ మహోన్నత జన్మేతి కథ్యతే జంతూనాం నరజన్మ దుర్లభం ఇతి వద్. పునరావృత్తిరహిత పరమపద ప్రాప్త్యర్థం మానవ జన్మన్యేవ మహావకాశో లభ్యతే. కింటు ఆధునికకాలే మానవో మానవత్వం విస్మృత్య పైశాచికాః క్రియాః కుర్వంతి సాక్షరాపి రాక్షసాః భవంతి ఇది పత్రికాభిః ప్రసారమాధ్యమైశ్చ జ్ఞాయతే. సంసారే అస్మిన్ సర్వత్ర విషయో అయం మీమాంస్యతే. బాలాః వృద్ధాశ్చ పరివార పరిత్యక్తాః అనాథ శరణాలయేషు వృద్ధాశ్రమేషు దైన్యజీవనం యాపయంతి. అభిమానైకధనాః వృద్ధాః విమానవిధం అసహమానాః ఆత్మఘాతినో భవంతి. ఏవం న భవేచ్చేత్ ఉపరియుక్త శాస్త్రోక్త మానవీయ మూల్యానాం జ్ఞానం సంపాద్య తస్య స్వజీవనే అనుపాలనం ఏకః ఏవ ఉపాయః. ఏవం ఏ కుర్వంతి తే ఇతరేషామపి స్ఫూర్తిదాయకాః భవంతి ఇతి విజ్ఞాప్య విరమామి విస్తరాత్. యద్ అవకాశం దత్తవద్భ్యः సర్వేభ్యः నమస్కారాన్ వికీర్య విరమామి విస్తరాత్.